नमस्कारः मित्राणि। अद्य वयम् एकां कथां शृण्मः। एकदा एकः काकः आहारार्थं भ्रमति। एकस्मिन् गृहे सः एकां रोटिकां चोरयित्वा उड्डयनं करोति। तं काकम् एकः शृगालः पश्यति। काकस्य मुखे रोटिकां दृष्ट्वा शृगालः चिन्तयति, कथमहम् एतां रोटिकां प्राप्नोमि इति। काकः एकस्मिन् वृक्षे उपविश्य रोटिकां खादितुम् उद्युक्तः भवति। तदा शृगालः तत्रागत्य, भवान् कियत् सुन्दरः अस्ति, भवतः पिच्छाणि बहूनि सुन्दराणि सन्ति, भवान् मधुरतया गायति इति अहं जानामि, कृपया भवान् एकं गीतं गायतु, श्रोतुमिच्छामि इति काकं प्रशंसति। तदा काकः शृगालस्य वचनं श्रुत्वा सन्तुष्टः भूत्वा गीतं गातुं मुखम् उद्घाटयति। तदा रोटिका अधः पतति। शृगालः तां रोटिकां स्वीकृत्य, भवान् सुन्दरः अस्ति न तु चतुरः इति उक्त्वा ततः धावति। पुनर्मिलामः। नमस्कारः। जयतु संस्कृतं, जयतु भारतम्।